नसाणु शरासनम रजताद्रिशृङ्गनिकेतनम् रत्नसाणु शरासनम रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानदसायकम् क्षिप्रदत्तपुरत्रयं त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः आश्रये पञ्चपादपपुष्पदग्धपदाम्बुजद्वयशोभितं बाललोचनजातपावकदग्धमन्मतविग्रहं भस्मदिग्धकळेवरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः आश्रये मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गशीकर सिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः आश्रये राजसखं भगाक्षघरं भुजङ्गविभूषणं यक्षराजसखं भगाक्षघरं भुजङ्गविभूषणं शैलराजसुता परिष्कृत चारुवामकलेवरं श्वेडनीलगळं परश्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः आश्रये कुण्डलेश्वर कुण्डलं वृषवाहनं
नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरं अन्धकान्तकमाश्रितमरपादपं शमनातकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै अमः आश्रये भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं मुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिवहनं चन्द्रशेखरमाश्रये मम किं करिष्यति वै व्यमः आश्रये क्षयं हरिदम्बरं भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परं अप्रमेयमनुतमं सोमवारिदभूताशन सोमपानिलकाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः आश्रये सृष्टिविदायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूतसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः आश्रये मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यत्पटे न हि तस्य मृत्युभयं भवेत् पूर्णमायुरारोगतामखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिम् अयत्नतः
आश्रये Thank you.